रुद्रारण्येषु जर्भूराडाचरन्ति उपप्रागाच्छसादम्बाज्यर्वा देवद्री च मनसा दीध्या नः अजः पुरो नीयते नाभिरस्यानु पश्चात् कवयो यन्ति रेभाः उपप्रागात् परमयत्सधस्थमर्भाग्यम् अच्छा पितरं मातरं च अद्या देवाञ्जुष्टातमो हि गम्या अथाशास्ते दाशुषे वार्याणि ॐ अग्नेर्मन्वे प्रथमस्य प्रचेतसोऽयं पाञ्चजन्यं बहवः समिन्धते विश्वस्यां विशिप्रविविशिवागुं समीमहे सनो मुञ्चत्पगुंहसः यस्येदं प्राणं निमिषद्यतेजति यस्य जातं जनमानं च केवलं स्तौम्यग्निन्नाथितो जोहति सनो इन्द्रस्य मन्ये प्रथमस्य प्रचेतसो वृत्रघ्नस्तो मा उपमामुपागुः यो दाशुषः सुकृतो हवमुपगन्ता सनो मुञ्चत्पगुंहसः यः सङ्ग्रामं नयति संवशी युधे यः पुष्टानि सगुं सृजति त्रयाणि स्तौमीन्द्रं नाथितो जोहवीमि सनो मुञ्चत्पगुंहसः मन्दे वां मित्रावरुणा तस्य वित्तगुं सत्यौजसा दृगुं हडायन्नुदेथे या राजा नगुं सरथं याथ उग्रातानो मुञ्चत वागसः यो वागं रथरुजुरश्मिः सत्यधर्मा मिथुश्चरन्तमुपयाति दूषयन्नु स्तौमि मित्रावरुणा नाथितो जोहवीमितौ नो मुञ्चत वागसः वायोः सवितुर्विदथानि मन्महेया वाग्मन्वद्विभृतो यौ च रक्षतः यौ विश्वस्य परिभूबभूपतुस्तौ नो मुञ्चत मागसः उपश्रेष्ठा न आशिषो देवयोर्धर्मे अस्थिरन् स्तौमि वायुगुं सवितारं नाथितो जोहवीमितौ नो मुञ्चत मागसः रथीतमौ रथी नामः प ऊतये शुभङ्गमिष्ठौ सुजमेभिरश्वैः ययोर्वां देवौ देवेष्वनिशितमोजस्तौ नो मुञ्चत मागसः यदयातं वहतु गुं सूर्यायास्त्रिचक्रेण सगुं सदमिच्छमानौ स्तौमि देवावश्विनौ नाथितो जोहवीमितौ नो मुञ्चत मागसः मरुतां वन्दे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशूनुः मे सुजमानूतये तेनो मुञ्चन्तेन सह तिग्ममायुधं वीडितगुं सहस्वद्दिव्यगुं शर्धः पृतनासु जिष्णु स्तौमि देवान् मरुतो नाथितो जोहवीभितेनो मुञ्चन्तेन सह देवानां वन्दे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशूनुः मे सुजमानूतये तेनो मुञ्चन्तेन सह यदिदं माभिशोचति पौरुषे येन दैव्येन स्तौमि विश्वां देवान्नाथितो जोहवीभितेनो मुञ्चन्तेन सह अननोज्ञानुमतिरन्विदनुमते त्वं वैश्वानरो न ऊत्या पृष्टो दिवि ये अप्रथेतामितेभिरोजोभिर्ये प्रतिष्ठे अभवतां वसूनां स्तौमि द्या वा पृथिवीनाथितो जोहवीभितेनोऽसीपरिवह्कृणोतं क्षेत्रस्य पत्नी अधिनो ब्रूयातम् स्तौमि द्या वा पृथिवीनाथितो जोहवीभितेनो मुञ्चतमगुंहसः यत्ते वयं पुरुषत्राय विष्ठा विद्वागुंसश्च कृमागच्छ नागः
कृधि स्पस्मागुम् अदितेरनागाव्येनागुम् सशिश्रथो विश्वगग्ने यथाह तद्वसवो गौर्यञ्चित्पतिशिता ममुञ्चताय चत्राः एवात्मस्मत्प्रमुञ्चाव्यगुं हः प्रातार्यज्ञे प्रतरान्न आयुः समसृज विखाने त्वामन्ना मद्वदाना परामना मान्ता आमे द्रपर्वतं विजात्वः स्वेदाद्धा राहा आवायत्दाना वाहान वाते वाओ हाओ हाओ
समर्पयामी जाड़तोड़ निचलुं समर्पयामी
तर्पयामि षोडश कणानि षोडशोपचारमुदु जाडतोडनिर्जनम् समर्पयामि जाडतोडनिर्जनम् समर्पयामि मज्जनमिदे षोडश कणानिधिकि षोडशोपचारमुलु जाडतोडनिर्जनमु समर्पयामि जाडतोडनिर्जनमु समर्पयामि वरपीतांबरुणको वस्त्रालंकारमिदे सरश्रीमंतुनकु भूषणमुनिवे वरपीतांबरुणको वस्त्रालंकारमिदे सरश्रीमंतुनकु भूषणमुनिवे धरणी धरुणकु गंध पुष्पधूपमुलु धरणी धरुणकु गंध पुष्पधूपमुलु किरणिदे कोटि सूर्य तेजुनकु दीपमु धरणी धरुणकु गंध पुष्पधूपमुलु किरणिदे कोटि सूर्य तेजुनकु दीपमु षोडश कणानिधिकि षोडशोपचारमुलु जाडतोडनिर्जनमु समर्पयामि जाडतोडनिर्जनमु समर्पयामि अमृतमथुनकु अदिवो नैवेद्यमु गविचंद्रनेत्रुनकु कर्पूरविडेमु अमृतमथुनकु अदिवो नैवेद्यमु गविचंद्रनेत्रुनकु कर्पूरविडेमु अमरिन श्रीवेंकटाद्रिनिधिदेवुनकु अमरिन श्रीवेंकटाद्रिनिधिदेवुनकु तनितो प्रदक्षिणालु दंडमुलु इविगु अमरिन श्रीवेंकटाद्रिनिधिदेवुनकु तनितो प्रदक्षिणालु दंडमुलु इविगु
षोडश कलानिधि षोडशोपचारमु गाढतोडनित्यम् समर्पयामि गाढतोडनित्यम् समर्पयामि षोडश कलानिधि षोडशोपचारमु गाढतोडनित्यम् समर्पयामि गाढतोडनित्यम् समर्पयामि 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 ప్రియము సల్లీ
పొనిగేటి తమక మేల పొసగి గుటిక నేల నిన్ను కదియు వేడుకను నిలుచున్నవాడు పొనిగేటి తమక మేల పొసగి గుటిక నేల నిన్ను కదియు వేడుకను నిలుచున్నవాడు ఎంత మోహముగాని ఇతడు నీ మీదను సంతస్తము బాయటు సరుసన్నాడు వేళ కూరిములు సారే కును విసరవేసణ గులిటు వేమారును పొసరవేళ కూరిములు సారే కును విసరవేసణ గులిటు వేమారును వెసరతుల మరగి శ్రీ వెంకటేశుడు గూడి వెసరతుల మరగి శ్రీ వెంకటేశుడు గూడి సుసరమున నీతోడ చొక్కుచున్నాడు వెసరతుల మరగి శ్రీ వెంకటేశుడు గూడి సుసరమున నీతోడ చొక్కుచున్నాడు ఎంత మోహముగాని ఇతడు నీ మీదను సంతతము పాయటు సరుసనున్నాడు ఎంత మోహముగాని ఇతడు నీ మీదను సంతతము పాయటు సరుసనున్నాడు సంతతము పాయటు సరుసనున్నాడు గుణములు వింటేను కుప్పబడి కోరికలు గుణములు
Lali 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 l
Thank you.